नारद उवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद श्रुतिस्मृतिपुराणानां रहस्यं तन्मुखाच्युतम् सर्वपापहरं देव येन विद्या प्रवर्तते केन वा ब्रह्मविज्ञानं किं नो वा मोक्षसाधनम् ब्रह्मणनं गतिः केन वा मृत्युनाशनम् ऐहिकमुष्मिकफलं केन वा पद्मलोचनम् वक्तुर्महस्य शेषेण सर्वनिखिलमादितः। श्रीनारायण उवाच साधु साधु महाप्राज्ञ सम्यक् पृष्ठं तया नघा शृणु वक्ष्यामि यत्नेन गायत्रष्टसहस्रकम् नाम्नां शुभानां दिव्यानां सर्वपापविनाशनम् सृष्ट्याद्यो यद् भगवता पूर्वे प्रोक्तं वमीमृते अष्टोत्तरसहस्रस्य ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोनुष्टुप तथा देवी गायत्रीं देवता स्मृता फलो बीजानि तस्यैव श्वराशक्तय ईडिताः अङ्गन्यासकरन्यासा भुज्यते मात्रकाक्षरैः अथ ध्यानं प्रवक्ष्यामि साधकानां हिता